నివేదిత టీవీ వీక్షకులకు శుభాశిష్యులు వేదనాది కార్యక్రమానికి పునఃస్వాగతం ఓం శ్రీ మహాగణాధిపతీరుభ్యో నమ శ్రీమహాసరస్వత్యే శ్రీ సంజ్ఞావుషాచ్చ్ఛాయా పద్మిసేత శ్రీ శ్రీ సమేత సూర్యనారాయణ పరబ్రహ్మణే నమో నమ పుష్కరపన్నై పుష్కరదండై పుష్కరై సగ్గు तस्ं विहायसे अग्नि प्रणेयोपाज ब्रह्मवादि वदंती कस्मा प्रणीते यीयते साणीतेयमसुह्यय चीयते ये असोभुवने्यनाता अभीष्ट का उपदा अग्नहोत्रे दर्शपूर्णमासो वसुबंधे चादुर्माश अथो आहु सर्वेषु यज्ञक्रतुष्विति एतद्ध स्मवा आहुस्यण्डिलाः कमग्निचिनुते सत्रियमग्निञ्चिन्वानः संवत्सरं प्रत्यक्षेण कमग्निचिनुते प्राणान् प्रत्यक्षेण कमग्निचिनुते चातुःत्रियमग्निञ्चन्वानः ब्रह्मप्रत्यक्षेण कमग्निचिनुते वैस्वसुजमग्निञ्चिन्वानः शरीरं प्रत्यक्षेण कमग्नचिन्ते उपावाक्यसुमग्नचिन्वान्त्यक्षेण कमग्नचिन्ते यम्मा कमग्रंचिवानि येवासु इतस्ा मुतस्चाती पाति तमिति यो वेदा वेद मिथुनवान्भव आपो वा अग्रेमूया मिथुनवान्भव यं वेद आपूवा इदमासन् सलिलमेव स प्रजापतिरेकः पुष्करपर्णैः समभवतु भवतु तस्यान्तर्मनसि कामः समवर्तता यदकुंसुजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा तद वदति तत्कर्मणा तद करोति तदेषाभ्यनू उक्ता कामस्तदग्रे समवर्तताधि प्रथमं यदासीतु ॐ शान्तिः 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 सर्वे जनाः सुघिनो भवन्तु श्रीसवितृसूर्यनारायणदेवतानुग्रहसिद्धिरस्तु